फितूर है तू, फितूर है तू। तेरे साथ मैं हूँ सुबह, तू ही सबसे पहले हो। हाँ, रातों में बातें तेरी ना नींद को दे जगा। तेरे पास हर पल रहूं, यही आरज़ू है मेरी। सांसों में तेरी महक हो, हाथों में हाथ तेरा। मेरे सीने की धड़कन है तू बन गया। माहिया मेरे माही, जानी याद जानी। माहिया मेरे माही, जानी याद जानी। कितना सोना तू हाँ, कितना सोना तू हाँ, कितना सोना तू हाँ। I didn't know about it. I got it when you stayed there. It's a funny picture actually. Oh, same? Yeah, same. Okay. Really? Oh, wait. Oh, sorry, left side. I can't do it. Your feet. More rice to take out of here. Oh gosh. One both hands. ओम श्री गुरुभ्यो नमः। ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमस्तवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिविश्वेदसाधनम् प्रणो देवी सरस्वती वाजेभिर्वाजनीवती वीणामवित्रयवत्। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। वागर्धाभिरसंवृक्तो वागर्धप्रतिपत्तये जगत्पितरौ वन्दे पार्वती परमेश्वरौ। ॐ गौरीमिशानो मापराधा येन स्तवत्नावते वन्दिन्दाग्निभ्यामोवाधामहेतान् वसवो रुद्रा आदित्यावरित्रशम्भोग्रं चेत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्र हवुता हवामहे योगोजिद्धनवीयस्वधिध्याः इमन्ना यज्ञं विहवेदुषस्वा अस्य कुर्वा हरिवामेति नन्द्वा देवीं वाजवजनयं तदेवाः तां विष्णुरूपा पशवो वदन्ति सा नामन्द्रे शमोर्जन्दुहाना धेनुर्वागस्मान्नमसुष्टतैतो उदान् रैट लाइक ऑन फ्रेंड अयं मुहूर्तस्य मुहूर्तोऽस्तु one second light the lamps Om Lakshmi Ksheraksamudhara Jatanajam Shrirangadameshwarim Dasi Bhuta Samasta Devatam Lokaikadipankuram Srimanmantakadaksharabdharvava Brahmendra Gangadharam Vam Trailokya Kudumbinim Sarasitam Vande Mukundappriyam Sarva Mangala Mangalye Shive Sarvarthasadake Sharanye Lyambage Devi Narayani Namostute Uddepya Sajadedo Bhadranaratam Mama
वसोगस्य हस्यमावह दीपनं च दिशो दिशा दीपं प्रज्वाल्य अलङ्कृत्य दीपज्योतिर्देवताभ्यो नमः गन्धपुष्पाक्षतान् समर्पयामि शुक्लाम्बरधरं विष्णुं दधिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुरं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीव देवेन्द्रेकं स्मरामि यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीहृदयो भूतिर्ध्रुवाणि धर्मधर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तु नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं तेषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो निनार्दनः आवदामहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते अच्युताय केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा हस्तं प्रक्षाल्य केशवाय नमः हस्तं प्रक्षाल्य केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अथोक्षयाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः ओम उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषां विरोधेन ब्रह्मकर्म समारभे ओम भूः and put this back. And put this back. That way? Yeah. एते भूमिभारकाः एतेषां विरोधेन ब्रह्मकर्म समारभे ओम भूः ओम भूः ओम भुवः ओम सुवः ओम महः ओम जनः ओम तपः ओम सत्यम् ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओमापो ज्योतिरसमुदं ब्रह्मभूर्भुवत्सवरं समस्तमुपात्तदृतक्षेत्वार परमेश्वरमुद्दिश्य परमेश्वरप्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते महाविष्णोः आज्ञया प्रवृत्तमानस्य द्यब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वैवस्पतमन्वन्तरे कलियुगे प्रथमे वाधे क्रौञ्चद्वीपे रमणकवर्षे ऐन्द्रगण्डे समस्तदेवता ब्राह्मण हरिहर गुरुजनदेवता सन्निधोषकाब्दे अस्मिन् वर्तमानव्यवहारे यान्द्रमानेन प्रभवादिषष्टिसंवत्सराणां मध्ये इदानीं श्रीप्लवनाम संवत्सरे उत्तरायणे वसन्तऋतौ वैशाखमासे कृष्णपक्षे मङ्गलकरषष्ट्यां रात्रः शुभवासृक्तायां शुभवासरे इंदुवादृक्तायां शुभनक्षत्रे श्रवणनक्षत्रिक्तायां शुभयोगे शुभकरणे मंगल सकलविशेषणविशिष्टायाम् अस्यां शुभतिथौ परमेश्वरमुद्दिश्य परमेश्वरप्रीत्यर्थम् अस्य जीवानस्य श्रीमान् स्मृतः गोत्रः नामधेयः भारद्वाजस्य गोत्रः अभिषेक कन्नन सर्वनामधेयः धर्मपत्नीवेदः श्रीमतः भारद्वाजगोत्रोद्भवस्य अभिषेक कन्नन सर्वनामधेयस्य धर्मपत्न्याः सहाना नाम्न्याः यजमानस्य धर्मपत्नीवेदस्य सह कुटुम्बानां क्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्यैश्वर्यावृद्ध्यर्थं मम धर्मपत्नी समेतस्य अस्माकं सह कुटुम्बानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य आनंद अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष
चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम इष्ट काम्यार्थ फल सिद्ध्यर्थम मम धर्मपत्नी समेतस्य अन्योन्य सुखजीवन सिद्धिद्वारा सततम शुभफल अवाप्त्यर्थम अवाप्तिः अर्धम मम विद्या वृत्ति उद्योग उद्योग कार्य व्यवहारेषु सर्वाभीष्ट सर्वकार्य दिग्विजय प्राप्त्यर्थम श्री रमादेवी समेत सत्यनारायण स्वामी संपूर्ण कृपा कटाक्ष अनुग्रह प्रसाद सिद्ध्यर्थम यथाशक्ति संभवित द्रव्यैः संभवित पदार्थैः संभवित नियमेन कल्पोक्त प्रकारेण यथाशक्ति ध्यान आवाहनादि षोडश उपचार पूर्वक यथाशक्ति रमादेवी समेत श्री सत्यनारायण स्वामी व्रत पूजाख्यम कर्म करिष्यमाणः आदौ निर्विघ्नेन व्रतमावाप्त्यर्थं महापूजां करिष्ये तदंगा when he is doing any kind of ritual, she do the sankalpam. At that time you have to pour the water on his hands, then you have to do it. Not only to do any ritual. Okay. When he is doing ajamanam, he have to give the water to you. When he is doing sankalpam, you have to give the water. तदंगा कलसाराधनं करिष्ये कलशं गन्धपुष्पाक्षतैर्भ्यच्च कलशस्य मुखे विष्णुः कंठे रुद्रस्मात्रतः मूले तत्रास्तु ब्रह्मा मध्ये मातृगणाधृताः क्षोधसागरादिवेदीपावसुन्दरादिवेदरिवेद समवेतो विदर्भणः अंगैः सहिताश्रये कलशामस्माश्रिताः कलशे विधातुपवित्रे वृहिष्ठिने भैरेग्नेश्वरदर्याभूव ईदकं सर्वं विश्वाभूतान्यावप्राणावापपचव आवो मृतमावत्सम्राटावो विराटावस्वराटावश्चन्द्रागस्त्यावो ज्योतिगस्त्यावो यजोगस्त्यावो सर्वा देवतावो भूर्भुवस्वरावो गङ्गेज्वने कृष्णे गोदावरी सरस्वती नर्मदे कावेरी जलेस्मिन् कावेरी तुङ्गभद्राजा कृष्णावेणी जगोदमे भागीरथीख्याताः पंचगंगा प्रकीर्तिताः आयान् महादेवता पूजार्थं कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं सम्प्रोक्ष्य एकदन्ता विद्महे प्रचोदयात् साङ्गं सायुधं सवाहनं सशक्तिपत्नी पुत्रवरार्वेदं नस्मिन्नर्दरामि महादेवतामावाहयामि स्थापयामि पूजयामि एकदन्ता विद्महे प्रचोदयात् प्राणं स्थापनं करिष्ये सनिधे पुनः प्राणवहिनो देवोकं जगत्स्येव सूर्यवच्चरं देवयान् स्वस्त्यमृतं वै प्राणानां ध्यास्तानोपैते स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव सरासनं गुरुः गणानां ज्येष्ठराजं ब्रह्मणां महागणपतये नमः ध्यायामि सुवर्णरत्नगजसिंहासनं समर्पयामि पादयोः समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नानं समर्पयामि आपोष्टामयोभिवस्तानमूर्जे दधातना महेरणाय चक्षुषे योवशिवदमोरहस्तस्य भाजेते हरः तीरिव मातरः तस्मा अरङ्गभामभो यस्तक्षयाय जन्मदा आपो जनयता जनः गणपते नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि
वस्त्रम् अभिवस्त्रास्मान् धेनुस्गा विमानाभिन्द्रा भर्तव्याभ्यत्वान्नो अस्त्रार्थम् अक्षतान् समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेः सहजं प्रस्तादु आयुष्यम् अग्रियं ऋतुमञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतार्थम् अक्षतान् समर्पयामि गन्धद्वारां दुराधरुषां कृष्णां ग्रीष्णीं दीपरीकं सर्वभूतानां दिव्यश्री चन्दनं समर्पयामि गन्धस्योपरि अलङ्करणार्थं वरदराचूर्णः कुङ्कुमविलेपनं समर्पयामि पुष्पाञ्जलिं समर्पयामि पुष्पैः अक्षतैः पूजयामि पुष्पैः अक्षतैः पूजयामि ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणपतये नमः भालचंद्राय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः ओम संबद्धगणपतये नमः ओम सुंदरगणपतये नमः ओम हेरंबगणपतये नमः ओम आदिमूलगणपतये नमः ओम मूषिकगणपतये नमः ओम मोदकगणपतये नमः ओम नर्धनगणपतये नमः ओम षोडशगणपतये नमः ओम वीरगणपतये नमः ओम विघ्नगणपतये नमः ओम पंचगणपतये नमः ओम महागणपतये नमः ओम नानाविध परिमलपत्र पुष्पाक्षतां समर्पयामि धूपमाग्रापयामि दिशाङ्गं कुकुलधूपं सुगन्धं च सुमनोहरं नाग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां महागणपतये नमः ओम धूपमाग्रापयामि ओम देव्य जीवनं च दिशो दिशा प्रत्यक्ष दीपं दर्शयामि धूपमाग्रापयामि दीपं दर्शयामि नमस्कार प्रदीप ओम प्रत्यक्ष दीपं दर्शयामि धूपदीपान्ते आचमनीयं समर्पयामि नैवेद्यं प्रोक्षावधिश्चापनरेकाक्षाभ्यां नमः सत्यं धर्ते वर्षिञ्जामि वर्तमस्तमृतो वस्तुनसि महागणपति सज्जस्कालयेदाच्छूतफलं निवेदयामि ओम प्रथमाय नमः ओम द्वितीयाय नमः ओम तृतीयाय नमः ओम चतुर्थाय नमः ओम पंचमाय नमः ओम ब्रह्मणे नमः ओम मध्ये मध्ये वाणिं अस्तो वृक्षालं पादो वृक्षालं के शुद्ध आत्मनेन समर्पयामि 5 times drop water here 5 drops here हस्तो वृक्षालं पादो वृक्षालं के शुद्ध समर्पयामि ताम्बूलादि सर्वोपचारान् प्रकल्पयामि पूर्वं एदर्गिदं हां इरुके पूर्णं दधाति मधव्यो सानेति एकदा ब्रह्मणो भारते जगदैवास्तेजो दधाति आनन्दमङ्गलप्रिय नीराजनं दर्शयामि रक्षां धारयामि नमस्करोमि ओम पार्वती सुतये हर हर महादेव भक्तवल्लभ महाकाय सुरकोटि प्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा आदिपूज्याय देवाय दन्तमोदकधारणे वल्लभ प्राणकान्ताय श्रीगणेशाय मङ्गलं महागणपतये नमः ओम सुवर्ण दिव्यमन्त्रपुष्पाक्षतां समर्पयामि आत्मा प्रदक्ष नमस्कारान् समर्पयामि यानि कानि पापानि जन्मान्तरकृतानि प्रकृष्टप्रसिद्धे प्रदक्षिणं करोमि पापसीद गणनायकान्यधारणास्तेनमेव ममास्मात् कार्यभावेन रक्ष रक्ष गणाधिपा महागणपतये नमः ओम आत्मप्रदक्षिणमस्कारान् समर्पयामि छत्रं धारयामि चामरं वीडयामि नृत्यं दर्शयामि वाद्यं घोषयामि गीतं श्रावयामि आन्दोलकानारोहयामि पुष्पानारोहयामि गजानारोहयामि समस्त राजोपचार भक्तोपचार शक्तोपचार मंत्रोपचार तंत्रोपचार यंत्रोपचार पूजान् समर्पयामि अस्य स्मृत्यादिनामोक्तिर्वक् पूजा क्रियादिषु न्यूनं संपूर्णायाति सत्य वन्दितो मंत्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपा यत्पूजितं मया देव परिपूर्णं ततस्पुतेन यथा ध्यानमावाहनादि षोडशोपचार पुण्य च भगवान् सर्वात्मका सर्वं श्री महादेवता सुप्रीता प्रसन्ना वरदा भवतु महादेवता प्रजापतित्या शिरसा गृह्णामि शतमानं भवति शतायुः पुरुषस्य सहस्रपरमादेवी शतमूला शताङ्कुरा सर्वगं हरत मे पापं दुर्वादस्व प्रणाशनि महागणपतिदेवता प्रसादे सर्वापि सर्वकारदिग्विजय प्राप्तिरस्तु यज्ञेन यज्ञवैदं तदेवानि धर्माणि प्रमाण्यासं देहनाकं महिमानस्तुते साध्यान् देवाः देवदेवानन्दभोगोऽस्तु यथास्थानं प्रवेशयामि रिपीट वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वा कार्యేషు सर्वदा महागणपतिं यथास्थानं प्रवेशयामि अद्यापयोक्तेन निष्ठायां तो परमेश्वरोच्चिष्टा परमेश्वर प्रीत्यर्थं पूर्वसंप्रकारेण
रमादेवी समेत सत्यनारायण स्वामी व्रत पूजाख्यं कर्म करिष्यमाण संगत्वेन आदो गणेशादि पंचबालक आदित्यादनुग्रहपूर्वक इंद्रादि अष्टदिक्पालक वाहन पूजां करिष्ये शोना पृथ्वी भवा दक्षरा निवेशने इच्छामस्रुतप्रदाः भूं सम्प्राप्य इमं वस्त्राणि विवसावसाधे इव क्षेत्रवन्तवसर्गाः अवातिरवनृतानुक्तावरुणासेते वस्त्रं मासाद्याया जाता पुरुषदेव देवेभ्यः त्रिकुपुरा अन्नाभरणा सर्वपराणा सहस्रतन्नाक्षिप्याकरसे दासमित्रे परिचिरे फेरिष्णेषुतने कलशं संस्थाप्य कलशस्योपरि एवं मे वरुणस्त्रो देहमहत्यावणयान्वा उत्राजके वदकं निक्षिप्य तस्योपरि पंचपल्लवान् क्षिप्य इमं मे वरुणस्त्रो देहमहत्यावणयान्वा उत्राजके अस्मिन् कलशे तीर्थराजं प्रणमावाहयामि स्थापयामि पूजयामि ब्रह्मादेवानां पदमेकवीनां विप्राणां महिषोदृगाणां येनावित्राणां वरुणानागं शोभा पवित्रमत्ये द्रेवन्नो अस्मिन् कलशे ब्रह्माणमावाहयामि स्थापयामि पूजयामि तदङ्गा ॐ गणानां त्वा गणपतिं नमामहे कविं कवीना भुवस्त्रवस्त्रं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानुचन्दन्नोद्भिस्ति सादरं साङ्गं सायुधं स्वाहनं सशक्तिवत्ने पुत्र परिवार समेतं गणपतिं लोकपालकमावाहयामि स्थापयामि पूजयामि ब्रह्मादेवानां पदमेकवीनां श्रीपुत्राणां महिषोदृगाणां शेनोपुत्राणागं तृणानागं शोभमुत्रेवन्न ब्रह्माणमावाहयामि स्थापयामि पूजयामि ॐ इदं विष्णुरुचक्रमे त्रेधान्वितदेवतं सवोढपञ्चवाकं सरे महाविष्णुमावाहयामि स्थापयामि पूजयामि कतृद्राज प्रचेदसे मे ढट्टमाय दग्धसे वोचेम शन्तमं कुले साङ्गं सायुधं सवाहनं सपत्नीपुत्रवार्मेदं रुद्रमावाहयामि स्थापयामि पूजयामि गौरेवाय सलिलार्कक्षत् एकपदे द्विपदे साधिपदे अष्टापदे नवपदे बभूवजे सहस्राक्षारमेव्यं साङ्गं सायुधं सवाहनं सभद्रवार्मेदं गौरीमावाहयामि स्थापयामि पूजयामि गणेशादि पंचबाल देवताभ्यो नमः प्रार्थना नमस्कारान् समर्पयामि गंगा आदित्यादि नवग्रहाराधनं करिष्ये सूर्यारिष्टेत सम्प्राप्ते सूर्यभूजां चकारयेत् सूर्यध्यानं प्रवक्ष्यामि आत्मपीठोपशान्तये कृष्णे नवसा वर्तमानो निवेशनमृतं मर्तञ्जा हिरण्य एवदारेण देवोय गुणार्वत्यन्न अग्निं दोतं मृडेवहेवतारं विश्ववेदं अस्ते अग्निसुकृतं गतद्रादिप्रदेशे मे दुट्टमाजप्रदेशे भवचेम संतमकं मृदेवं भूर्भुवस्वः सूर्यग्रहागस्त्या सूर्यग्रहं रक्तवर्णं रक्तगन्धं रक्तवत्वं रक्तमाल्याभरणं रक्तच्छत्रध्वजारथवताकाशपदं दिव्यरथनारुणं वीरं प्रदक्षिणे गुरुवानं ग्रहमण्डलपुष्पग्रहे मध्ये उत्लाकारमण्डले गूढफलान्यस्य भगवन्तमदेवतापत्यदेवताहित सूर्यग्रहमावाहयामि स्थापयामि पूजयामि स्थापनान्तरमिदं मर्घ्यमिदं पात्रमिदं माधवदीं समर्पयामि तदङ्गा चन्द्रग्रहाराधने विनियोगः चन्द्रारिष्टेत सम्प्राप्ते चन्द्रभूजां चकारयेत् चन्द्रध्यानं प्रवक्ष्यामि मनपीठोपशान्तये नवपदे बभूवशे हस्ताक्षरमेभ्यं चन्द्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्याभरणं श्वेतच्छत्रध्वजारथवताकाशपदं दिव्यरथनारुणं वेदं प्रदक्षिणे गुरुवान् घमण्डले सूर्यग्रहस्य आग्नेयदिग्भागे देवतापत्यदेवताहित चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि भुजारिष्टेत सम्प्राप्ते भुजभूजां चकारयेत् भुजध्यानं प्रवक्ष्यामि रोगपीठोपशान्तये ॐ भवस्वः अग्निर्मोर्धानवक्कगणपति प्रवियायन्तभागं देवेशोरा प्रवे भवादक्षरा निवेशने इच्छानं सुप्रदाः क्षेत्रस्मृतनादिकं निधेन वलयावधे गामक्ष्मं बोधेत्रादनो वडादृशे ॐ भूर्भुवस्ताङ्गारग्रहागस्याङ्गारग्रहं रक्तवर्णं रक्तगन्धं रक्तोज्ज्वलत्वमाल्याभरणं दिव्यरथनारुणं मेरु प्रदक्षिणे गुरुवान् ग्रहमन्यसूर्यग्रहस्य दक्षिणदिग्भागे त्रिकोणाकारमण्डले आढकदान्यस्य भगवन्तदेवतापत्यदेवताहित अंगारग्रहमावाहयामि स्थापयामि पूजयामि तदङ्गा बुधग्रहाराधने विनियोगः भुजारिष्टेत सम्प्राप्ते बुधभूजां चकारयेत् बुधध्यानं प्रवक्ष्यामि बुद्धिपीठोपशान्तये प्रतिजाकेर्विट्टाभूर्ते सुखं श्रीरामेजामनग्रन्थकृष्टा पितरं इमां वादाकं सिद्धेदवेदम् इदं वेदोर्चक्रे त्रेतादितदेवतं समूढमुखभागमाय सहस्रयेत शाप्रजः सहस्राक्षसहस्रानभोक्तिष्ठदत्तात्तिरिष्टत्तजानभोक्तिभद्रोस्वा उदग्रहागस्यावग्रहं पीतवर्णं पीतगन्धं पीतपुष्पं पीतमाल्यापं पीतच्छत्राध्वजारथवताकाशं दिव्यरथनारुणं प्रदक्षिणे गुरुवान् ग्रहमण्डले सूर्यग्रहस्य ईशान्यभागे बाणाकारमण्डले उद्गतान्यस्य देवतापत्यदेवताहित
बुधग्रहमावाहयामि स्थापयामि पूजयामि तदङ्गात् गुरुग्रहाराधने विनियोगः गुरुवरिष्ठेतु सम्प्राप्ते गुरुभूजां च कारयेत् गुरुध्यानं प्रवक्ष्यामि पुत्रपीठोपशान्तये ॐ बृहस्पते अद्यधर्यो अर्हाद्यमद्विवादिकृतमध्यनेषु यद्देव यत्यवधत्तप्रियादस्मात् गर्भेन्देह चित्रं ब्रह्मजज्ञानं प्रथमं पुरस्तात् विषेवरुजोवेनावः तपद्रिया उपमास्य विष्टारसत्सजानसस्वान्द्रम्भो विश्वधस्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः बृहस्पतिग्रहे आगस्त्य कनकवर्णं कनकगन्धं कनकपुष्पं कनकमाल्याम्बरधरं कनकच्छत्रध्वजरफलदाकारं दिव्यरथ समारूढं मेरुं प्रदक्षिणे गृहाणं ग्रहमण्डले सूर्यग्रहस्य उत्तरदिग्भागे दीर्घचतुस्राकारमण्डले जनकदान्योपरि भगवन्तं मतिदेवता प्रत्यदेवताहीन बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि शुक्रग्रहाराधने विनियोगः रारिष्टेतु सम्प्राप्ते शुक्रभूजां च कारयेत् शुक्रध्यानं प्रवक्ष्यामि पत्रिपीठोपशान्तये ॐ भूर्भुवस्वः शुक्रन्ते अन्यज्जितन्ते अन्यत्रिरूपे अहनेजोरिवासे विश्वाहि मायावसुत्पदावो भद्रादे पूष्ण्यहरादिरस्तु इंद्राणी मासनारुषभक्ने महात्रम नक्यस्य अपरं जनदरसामरदेवते इंद्रमरुत्वेह बाहि सोमयुधाचार्यादेवस्य तव प्रणेत तपसोरधर्मन्नाविवासन्त कवयस्य यज्ञाः ॐ भूर्भुवस्वः शुक्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्याम्बरधरं श्वेतच्छत्रध्वजरफलदाकारं दिव्यरथ समारूढं मेरुं प्रदक्षिणे गृहाणं ग्रहमण्डले सूर्यग्रहस्य प्राग्दिग्भागे पञ्चकोणाकारमण्डले राजमाशधान्योपरि भगवन्तं देवता प्रत्यदेवता हिता शुक्रग्रहमावाहयामि स्थापयामि पूजयामि तदङ्गसने ग्रहाराधने विनियोगः संजरिते सम्प्राप्ते सनिध्यानकारयेत् सनिध्यानं प्रवक्ष्यामि प्राणपीठोपशान्तये नीलाञ्जनं समाभासं सर्वपुत्रं ममाग्र्यं छायामाप्तान् सम्भूतं तं नमाभिनेत्रं समग्निरग्निभिस्करत्यन्नस्तपरसूर्यः संवादो वात्परपा अवस्थितः यमायसो मघुं सुनुदयमादजुहुता हरे तमगुं यज्ञो गच्छत्यग्नदूतोरङ्कृतः प्रजापतेनत्पदेतान् विඤ्ञो विश्वाजातान् भुवात्कामास्ति मस्तन्नास्तु भयकृत्यामुदैवैणां भूर्भुवस्वासनेचग्रहगस्य स्नेस्तग्रहं नीलवर्णं नीलगन्धं नीलपुष्पं नीलमाल्याम्बरधरं नीलच्छत्र ध्वजरदुरागादुकं दिव्यरथसमारूढं मेरुं प्रदक्षिणे गृहाणं ग्रहमण्डले सूर्यग्रहस्य पश्चिमदिग्भागे धरदाकारे धरधान्योपरि भगवन्तं मतिदेवता प्रत्ययदेवता स्नेस्त्रग्रहमावाहयामि स्थापयामि पूजयामि तदङ्गराहग्रहाराधने विनियोगः परिष्टेतु सम्प्राप्ते राघुभूजां च कारयेत् राघुध्यानं प्रवक्ष्यामि चक्षुष्पीठोपशान्तये चित्र आभवतु ते तथा वृथस्तघागया वृता आलिङ्गो प्रश्निरक्रमेण धनन्मापदं पुनः पितरं च प्रयन्सुवः नमोऽस्तु सत्त्वेभ्यो एके च पृथिवी मनो ये अन्तरिक्षे दिविदेभ्यस्तर्पेभ्यो नमः राहुग्रहे आगच्छ राहुग्रहं धूम्रवर्णं धूम्रगन्धं धूम्रपुष्पं धूम्रमाल्याम्बरं धूम्रच्छत्रध्वजरफलदाकारं दिव्यरथसमारूढं मेरुम् अप्रदक्षिणे गृहाणं ग्रहमण्डले सूर्यग्रहस्य निर्विभागे दुर्भाकारमण्डले माशधान्योपरि भगवन्तं देवता प्रत्यदेवता हित राहुग्रहमावाहयामि स्थापयामि पूजयामि तदङ्ग केतुगणाराधने विनियोगः परिष्टेतु सम्प्राप्ते केतुभूजां च कारयेत् केतुध्यानं प्रवक्ष्यामि ज्ञानपीठोपशान्तये ॐ भूर्भुवस्वः ॐ केतुं गृह्णन्न केतुवेदेशमर्यादेशे सचित्रयत्रं जयं तस्मै तत्र क्षात्रा क्षेत्ररथं वयोधां चन्द्रं पुरीं पुरीरं बृहं तञ्चन्द्रचन्द्रामदेवत्वा ब्रह्मादेवानां पदवे कवीनां विप्राणां महेशो मृगाणां येनागुणानागं द्रोणानागं शोभा पवित्रमत्येतदेवन्नो केतुगणे आगच्छ केतुगणं चित्रवर्णं चित्रगन्धं चित्रपुष्पं चित्रमाल्याम्बरधरं चित्रच्छत्रध्वजरफलदाकारं दिव्यरथसमारूढं मेरुम् अप्रदक्षिणे गृहाणं ग्रहमण्डले सूर्यग्रहस्य वायुदिग्भागे ध्वजाकारमण्डले कुलुप्तधान्योपरि भगवन्तं देवता प्रत्यदेवता हित केतुगणमावाहयामि स्थापयामि पूजयामि आदित्याय सोमाय मंगलाय च बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः आदित्यावरेताभ्यो नमः नमस्कारान् समर्पयामि इंद्रं वो विश्वदस्रहरामहे जनेभ्यः अस्माकमस्तु केवलः लक्ष्मीन्द्राय नमः पूर्वदिग्भागे इंद्रं दिक्पालकमावाहयामि स्थापयामि पूजयामि अग्निं दोतं मुनिमहे आग्नेय दिग्भागे अग्निं दिक्पालकमावाहयामि स्थापयामि पूजयामि यमाजसोमकं सुनुत यमाजजुहुताहरे
द्वारं कृतः दक्षिण दिग्भागे दिक्पालकमावाहयामि स्थापयामि पूजयामि मोषणं परा दिग्भागे दिक्पालकमावाहयामि स्थापयामि पूजयामि इमं मे वरुणस्पृदेहमध्यात्मयात्मामोस्तुराजके पश्चिमदिग्भागे वर्णं दिक्पालकमावाहयामि स्थापयामि पूजयामि ओम तमवाजवर्तस्पेत्यावादुदावांशावणीमहे ओम पश्चिमदिग्भागं दिक्पालकमावाहयामि स्थापयामि पूजयामि वायुदिग्भागे ओम दिक्पालकमावाहयामि स्थापयामि पूजयामि सोमो देवं सोमो अनन्तपादकं सोमो वीरं कर्मण्यं दधातु साधर्यं जन्मं ददातु तस्मै उत्तरदिग्भागे कुबेरं दिक्पालकमावाहयामि स्थापयामि पूजयामि तमीशानं जगदस्तस्मिन् धियं जन्मो देवहुमय मुजानो धावेसा दासाद्रुते रक्षा पारिणस्ते ईशान दिग्भागे ईशान दिक्पालकमावाहयामि स्थापयामि पूजयामि अस्मे रुद्रामेह न पर्वतासो वृत्रहत्ये बरोहूत सजोषा एस्तन्ते देववेदाय प्रापन्देवा ऊर्ध्वदिग्भागे आकाशदिग्भागे ऊर्ध्वदिक्पालकमावाहयामि स्थापयामि पूजयामि सोनापृथ्वी भवान् वृक्षरा निवेशने इच्छान विप्रदाः अधो दिग्भागे पृथ्वीमावाहयामि स्थापयामि पूजयामि ओम इदं विष्णुर्यक्रमे त्रेधानिद देवतं समर्वच्चवाकं सुरे सत्वनामं द्वयत्रधी रावण सावाज वक्रदात्रासकाल सख्यान जानते भद्रेतां लक्ष्मीर्निहितादिवाचे नारायणाय विद्महे वासुदेवाय तन्नो विष्णु प्रचोदयात् महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् अस्मिन् कलशे अस्मिन् बिम्बे अस्मिन् त्रिलोकादेवी तस्मात्मादेवतामावाहयामि स्थापयामि पूजयामि तदङ्गा प्रतिमा शोधनं करिष्ये అభిషేకానికి విగ్రహం ఇస్తాను అభిషేకానికి విగ్రహం ఇస్తాను ओम नामोष्टाम योवश्चिवदमोरहस्तस्य भाजे देहनः पशुधीरवनाभनः विस्मारङ्गमानवो यस्तक्षया जन्मदापो नेतादनः शुद्धस्नानं समर्पयामि पाप्याजस्पदमेत ते विश्वदत्तोमवृष्णेयं भवराजस्य क्षीरे रस्तपयामि दरिक्रावण्णो अकारयं जित्मारत्वस्य वाजनः शिरभिनामुखागत्प्रन आयोगुं सिधारयत् दधिना स्तपयामि शुक्रमधिज्योतिरसि तेजोसि देवो वस्सवितोत्पन्नात् तच्छिद्रेण पवित्रेण वसो सूर्यस्तरस्मिभिः आज्येन स्तपयामि मधुवातारदायते मधुक्षरत्नसिद्धवः नाभिः सन्तोषधीः मधुनक्तमदोदुपार्थिवगं व्रजः मधुज्योतिस्तनपिता मधुमान्नावनस्तधर्मान्मुद्सूर्यः माघेकावो बन्धुनः ओम मधुना स्तपयामि श्वाधुपवस्पदिव्या जन्मने स्वादिरेन्द्राय सहवेदनाम्ने श्वाधर्मित्राय वरुणाय वायवे बृहस्पतये मधुमदाभ्यः शक्करया स्तपयामि सहस्रधीरुषा पुरुषः सहस्रभावं वित्पतो वृत्वा पुरुष एवेदकं सर्वं भूतं यश्च भव्यं उदावृदत्तस्तेषानः एतावानस्तु महिमा ध्यायागश्च पूरुषः पादोश्च विश्वाभूतानि पादस्यामृतं दिवि पादोर्ध्वोदयेत् पुरुषः
स्नेहा भवात् पुनः तदा विश्वं व्यक्रामत् अनानसने अपि तस्मात् विराट जायत राजो अधिपूरुषः जातो अत्यरिष्यत भूमिमतो पुरः यत्पुरुषेण हविषा देव यज्ञमतन्वतः सन्तोऽस्यादीराद्यो युत्मशरत्तभिः सप्तास्यासन् बलिदयः तथमिदकृता देवायज्ञं तन्वाना पुरुषं पशुं तं यज्ञं बर्हिः प्रोक्षन् जातमकृतः हेन देवाय जन्ता साध्यार्हयश्च ये तस्मात् यज्ञात् सर्वभूतः संवृतं बृहदाज्यं पशुकृष्टाकृश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः प्रजत्सामानि यज्ञरे छन्दागं यज्ञरे तस्मात् यजस्तस्मात् अजायत तस्मादजायन्त एकेजो भयातः गावो यज्ञरे तस्मात् जाता अजावयः यत्पुरुषं विदधुः कदिधाव्यकल्पयन् सुगङ्गमस्य गो बाहु काभूरुवादा उच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृतः पूर्वोदरश्च यत्मैस्यः मध्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शेष्णोद्यो समवर्तत पद्भ्यां भवत्य स्तोत्रात् तथा लोकाकम्पकल्पयन् वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु वारे सर्वाणि रूपाणि चित्रधीरः नामानि कृत्वा विभजनिधास्ते धाता पुरस्ताद्मुदाजहार चक्रप्रविद्वान् मृदक्षदस्रः तमेवं विद्वान् अमृत एव भवति नान्यर्पं धायनाय विद्यते यज्ञेन यज्ञमयन्त देवाः तानि धर्माणि प्रथमान्यासन् ते अनाथं यत्र पूर्वे स्वाध्यासन्त देवाः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः विष्णोर्नुकन्वीर्यानि प्रभोजन्य पार्थिवानि विममे रचाकुंसियोऽस्कभाजदुत्तरकं तदक्रं विचक्रमाणस्त्रेधोर्काजो विष्णोरराटमधि विष्णो दृष्टमधि विष्णो स्वप्तेश्वर्विष्णो स्योरधि विष्णो ध्रुवमधि वैष्णवमधि विष्णवे स्वा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् Dapat napkin. हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां नः वः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां प्रथमध्याम् अस्तिनादप्रबोधिनीं श्रियं देवीमवर्तये श्रीर्मा देवी जगदाम् तां ज्योत्स्मितां हिरण्यप्राकारामां तृप्तां दर्पयन्तीं पद्मे स्मितां पद्मवर्णां तामिहोपक्वये श्रियं चन्द्रां प्रभासां यदधाद्गुणन्तीं श्रियं लोके देवदुत्तामुदाराम् तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे रच्यतां तामुणे आदित्यवर्णेन पशोति जातो वनस्पतिस्तव वृक्षोद बिल्वः तस्य स्वदानि तवसानि सन्तु मायान्तरायाश्च भाग्या लक्ष्मीः उभयगवान् देवतः कीर्तिश्च मलिनाथः प्रादुर्भूतोऽस्मि रात्रेऽस्मिं कीर्तिरब्धं ददातु मे सुखिभासामलां ज्येष्ठामलक्ष्मीर्नादयाम्यहम् अभूतमसमर्थं च सर्वान् निर्नरमेग्रहात् कन्दद्वारां दुरादर्शामित्यपुटाङ्गरीषिणीं
ईश्वरेकं सर्वभूतानां तामिह वक्पये प्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनधक्काममाबोधिं भाजस्तत्यवधीमहि पशूनागं गोपमन्नस्मयत्रेदान्यतः कर्दमेन प्रयाभूता परिदं भवकर्दमा श्रियं वादय मे कुले मातरं पद्ममालिनीम् आपस्यन्तसिद्धानि जिपीवस मे गृहे निजदेवीं मातरग् श्रियं वादय मे कुले आर्द्रां पुष्करणे पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो वावः आर्द्रां विकरणीं मृष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो वावः तां महावह जातवेदो लक्ष्मी मनभगामिनीं यस्यां हिरण्यं प्रभूतङ्गावोदाचोद्वान्देजं पुरुषानकं महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ शान्ति अस्मिन् बिम्बे अस्मिन् कलशे अस्मिन् छत्रपटे रमादेवी समेत सत्यनारायण स्वामी देवतामावाहयामि स्थापयामि पूजयामि तदङ्गा प्राणप्रतिष्ठापनं करिष्ये अस्य श्री रमादेवी समेत श्री सत्यनारायण स्वामी प्राणप्रतिष्ठापन महामन्त्रस्य ऋग्यचित्तमन्वे छन्दांसि प्राणशक्तिपरादेवता हरां बीजं ह्रीं कोलकं ओम क्लीं कीलकं ओम शक्तिः परमादेवी समेत सत्यनारायण स्वामी प्राणप्रतिष्ठापन जपे विनियोगः हरामष्टाभ्यां नमः ह्रीं तज्जनीभ्यां नमः हुरुमध्यमाभ्यां नमः हरैमनामिकाभ्यां नमः हरों कनिष्ठिकाभ्यां नमः हरः करदलकृष्णाभ्यां नमः हरां हृदयाय नमः ह्रीं सरसे स्वाहा हुरुं शिखायै वषट् हरैं कवचाय हुं हरौं नेत्रत्रयाय वौषट् हरः अस्त्राय पट् भूर्भवस्रोदिग्बन्धः ध्यानं शान्ताकारं भुजगसेनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृदयारगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ The palms hold it here, like umbrella, yes. ओम अस्ने देवनरत्नादि क्षपण प्राणमहेनो आदेहवगं जपस्येव सूर्यवज्रं देवडया आनस्ते मृदं वै प्राणामृतमः प्राणानेधास्तान उपवैते किमतां संसकल्स्य स्थिरो भव वरदो भव सुखो भव प्रसन्नो भव स्थिरासनं गुरु स्वामिन् सर्वजगन्नाथाय पूजानुधानकं धामृद्भावेन बिम्बेस्मिन् कलशेस्मिन् पीठेस्मिन् सन्निधिं गुरु ध्याये सत्यं गुणातीतं गुणत्रयसंयुतं लोकनाथं त्रिलोकेशं कौस्तुभावनमरं शिवत्वभूषण गोविंदं गोकुलानंदं ब्रह्माद्यै भूषितं ब्रह्मादेवी कृष्णात्मामनेन मावं नमस्कारान् समर्पयामि सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् भूमिस्पृतवृत्तादिष्टदशाङ्गुलम् आवाहनं समर्पयामि पुरुष एवेदकं सर्वं यद्भूतं यश्च भूयमुदामृतस्तेजानः सुवर्णात्मकं समर्पयामि एतावान् पूर्वः पादोष्पाभूतानि निवादिस्यावृद्धि Take the palms and throw the water here and put the head three times. पादयोः पादसमर्पयामि त्रिपादोर्ध्वे स्पुरुषा पादोऽस्येह भवात्मा ततो विष्णुं यक्रामधु अर्घ्यं समर्पयामि शासनानधे तस्मात् विराजयायिता विराजतु पुरुषः सजातोऽस्तिरश्चिता मुखे आचमनीयं समर्पयामि यत्पुरुषेण अभिषा देवा इन्द्रौ सन्तोऽस्याजीदाज्यं ग्रीष्मयत्पुष्कृतभिः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं सिद्धान् समर्पयामि सप्तास्यासन् प्रदेयः त्रिसप्तकृताः देवाय यज्ञन्दन् बाणाबद्धन् पुरुषमुखमस्तार्थमक्षणान् समर्पयामि तं यज्ञं बलेः प्रोक्षणो पुरुषं जातवकृतः तेन देवायन्ता साध्यारधेस्ते इति यज्ञोपितार्थमक्षणान् समर्पयामि तस्मात् यज्ञात् सर्वदारसामानिकरे चन्दाकुं यज्ञरे तस्मात् विजिस्तस्मादजायिता इति दिव्यस्त्री चन्द्रं समर्पयामि हर्द्राचूर्णमा कुङ्कुमदेवं समर्पयामि सर्वामृतार्थं पुष्पाक्षतान् समर्पयामि तस्मात् जायन्ता यज्ञेजो व्यापितः गावो यज्ञरे तस्मात् जाता जावयाः पुष्पाञ्जलिं समर्पयामि पुष्पैः अक्षतैः पूजयामि केशवाय नमः पादपूजयामि गोविन्दाय नमः गुरुगोविन्दं पूजयामि अमघाय नमः जान्मूलि विष्णुस्य घटिं पूजयामि क्षिस्ताग्रभक्ताय नमः वृक्षं पूजयामि स्मृतिचक्रसङ्गवाणि कल्पं बाहुं पूजयामि कम्बुकण्ठानुकण्ठं पूजयामि पूर्णेन्द्रभोक्त्रां पूजयामि नासाग्रमुक्तिका नासिकां पूजयामि सूर्यचन्द्राग्रहाण नेत्रे पूजयामि सहस्रदर्शे सर्वपूजयामि श्री रमादेवी समेत सत्यनारायण स्वामिने नमः सर्वाङ्गानि पूजयामि ओम सत्यनारायणाय नमः सत्यदेवाय नमः ओम सत्यदेवाय नमः ओं सत्यनाथाय नमः ओं सत्यसाक्षिणे नमः ओं सत्यभोगाय नमः ओं सत्यज्ञानाय नमः ओं सत्यज्ञानप्रियाय नमः ओं सत्यनिधये नमः ओं
सत्य संभवाय नमः ओम सत्य भूताय नमः ओम सत्य प्रभवाय नमः ओम सत्येश्वराय नमः ओम सत्य कर्मिणे नमः ओम सत्य पवित्राय नमः ओम सत्य मंगलाय नमः ओम सत्य गर्भाय नमः ओम सत्य प्रजापतये नमः ओम सत्य विक्रमाय नमः ओम सत्य सिद्धाय नमः ओम सत्य भूताय नमः ओम सत्य नीराय नमः ओम सत्य भोधाय नमः ओम सत्य धर्माय नमः ओम सत्य आकृताय नमः ओम सत्य संतुष्टाय नमः ओम सत्य पराजनाय नमः ओम सत्य पराजनाय नमः ओम सत्य पूर्णाय नमः ओम सत्य उन्नताय नमः ओम सत्य शास्त्रदाय नमः ओम सत्य प्रवर्तनाय नमः ओम सत्य विभवे नमः ओम सत्य प्रेष्ठाय नमः ओम सत्य ज्येष्ठाय नमः ओम सत्य विक्रमाय नमः ओम सत्य धन्विने नमः ओम सत्य मेधाय नमः ओम सत्याधिपाय नमः ओम सत्य दृढवे नमः ओम सत्य कलाय नमः ओम सत्य वत्सलाय नमः ओम सत्य वसवे नमः ओम सत्य मेघाय नमः ओम सत्य रुद्राय नमः ओम सत्य ब्रह्मणे नमः ओम सत्य अमृताय नमः ओम सत्य भेदोक्ताय नमः ओम सत्य चतुरात्मने नमः ओम सत्य भोक्त्रे नमः ओम सत्य सचये नमः ओम सत्य गीताय नमः ओम सत्येन्द्रियाय नमः ओम सत्य संग्रहाय नमः ओम सत्य भेदाय नमः ओम सत्य स्वर्गाय नमः ओम सत्य वैद्याय नमः ओम सत्य प्यूषाय नमः ओम सत्य यमाय नमः ओम सत्य मोगाय नमः ओम सत्य सुरानन्दाय नमः ओम सत्य नागराजाय नमः ओम सत्य तपस्याय नमः ओम सत्य सिंहाय नमः ओम सत्य मृगाय नमः ओम सत्य लोकपालकाय नमः ओम सत्य श्रिताय नमः ओम सत्य भूताय नमः ओम सत्य दिक्पालकाय नमः ओम सत्य धनुर्धराय नमः ओम सत्य भुजाय नमः ओम सत्य वागाय नमः ओम सत्य गुरवे नमः ओम सत्य न्यायाय नमः ओम सत्य साक्षिणे नमः ओम सत्य संप्रदाय नमः ओम सत्य संप्रदाय नमः ओम सत्य वरेण्याय नमः ओम सत्य भाजवे नमः ओम सत्य सत्याश्रिताय नमः ओम सत्यानन्दाय नमः ओम सत्याधिराजाय नमः ओम सत्य शरीरवृताय नमः ओम सत्य गुह्याय नमः ओम सत्य नित्यानन्दाय नमः ओम सत्य सदानन्दाय नमः ओम सत्य नालाय नमः ओम सत्यास्त्राय नमः ओम सत्य कालाय नमः ओम सत्य भागवे नमः ओम सत्य मुख्याय नमः ओम सत्य जिह्वाय नमः ओम सत्य दंत्राय नमः ओम सत्य नासिकाय नमः ओम सत्य श्रोत्रिताय नमः ओम सत्य चक्षुषे नमः ओम सत्य शिरते नमः ओम सत्याभरणाय नमः ओम सत्यायुधाय नमः ओम सत्य श्रीवल्लभाय नमः ओम सत्य गुप्ताय नमः ओम सत्य पुष्कराय नमः ओम सत्य दुर्जयाय नमः ओम सत्य पामरताय नमः ओम सत्य गृहरूपिणे नमः ओम सत्य ब्रह्मणाय नमः ओम सत्य परम पुरुषाय नमः ओम सत्य नारायणाय नमः ओम सत्य देवाय नमः ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम श्री रमादेवी सहित सत्यनारायण स्वामी नमस्ते महामाये श्रीपीठे सरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते आदित्याय सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्चारागे केतवे नमः ओम इंद्राय नमः ओम अग्नये नमः ओम निरुदये नमः ओम वरुणाय नमः ओम वायवे नमः ओम कुबेराय नमः ओम ईशानाय नमः ओम ऊर्ध्वपुरुषाय नमः ओम पृथिव्यै नमः ओम गणपतये नमः ओम ब्रह्मणे नमः ओम रुद्राय नमः ओम गौर्ये नमः ओम आवाहिता श्री रमादेवी समेत श्री सत्यनारायण स्वामिने नमो नमः ओम नानाविध परिमलपत्र पुष्पाक्षतान् कुङ्कुमार्चनान् समर्पयामि यत्पुरुषं विदधो कथिताय कल्पयन् उगन्यमस्तको भागो आहुर्वादाच्यते ब्राह्मणो द्विगुमाग्रापयामि ब्राह्मणो त्रिगुमादेति बाहुराजन्यक्रः पूर्वदुदस्यस्याः प्रत्यक्षदीपं दर्शयामि ध्रुवदीपान्ते Take the pot and share the water here. ध्रुवदीपान्ते आत्मनीयं समर्पयामि नैवेद्यं Just one time. Mama, only coconut. नैवेद्यं प्रोक्षावृहिश्चावं भूर्भुवस्वावं तत्सवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् Yeah, it's okay. Sprinkle the water.
on top of both programs. सत्यनारायण स्वामिने नमः विशेषतः सकल भागान् निवेदयामि ओम प्रथमाय नमः ओम द्वितीयाय नमः ओम तृतीयाय नमः ओम चतुर्थाय नमः ओम पंचमाय नमः ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा दानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा. Take the bond after water in the plate, 5 drops. हस्तो वृक्षालं पादो वृक्षालं मुखे शुद्धा आचमनीयं समर्पयामि. भूगी प्रथमायुक्तं नागपर्वतेरितं कर्पूरज्योतिर्युक्तं ताम्बूलं मधुरुच्यताम्. ताम्बूलात् सर्वविचारान् प्रकल्पयामि. वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमधत्तु वारे सर्वाणि रूपाणि चित्रधीरः नामानि कृत्वा विविधयथास्ते. प्रियकान्ताय कल्याणहृदयेर्दयार्थिनाम् श्रीवेङ्कटनाथाय श्रीनिवासाय मङ्गलम्. आनन्दमङ्गल शुभकर सुन्दर धीरात्रयामि रक्षां धारयामि नमस्करोमि. वेणुगण्डवाण वेङ्कटरमण गोविन्द गोविन्द. सत्यनारायण भगवान की जय. धाता पुरस्ताजमदाचार शक्र प्रविद्वान् प्रयस्सदस्रः तमेवं विद्वान् अमृतयोवते नान्यपन्थायनाय विद्यते. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्. महादेव्यै विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्. आवाहित रमादेवी समेत सत्यनारायण स्वामिने नमः. ओं तपवादारन्दयोः वेदोक्त भक्तिपूर्वक सुवर्ण दिव्य मंत्रपुष्पाक्षतान् समर्पयामि. यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनन्दे प्रदक्षिणपदे पदे प्रकृष्टपापनाशाय प्रकृष्टफलसिद्धये प्रदक्षिणं करोमि त्वा प्रसीद जनार्दन. अन्यथा नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन रक्ष रक्ष जगदीश्वर रक्ष रक्ष परमेश्वर. आवाहित रमादेवी समेत सत्यनारायण स्वामिने नमः. ओम आत्म प्रदक्षिण नमस्कारान् समर्पयामि. सर्वोपचारान् पूजान् समर्पयामि. अमोघं पुण्डरीकाक्षं नृसिंहं दैत्यसूदनं ऋषिकेशं जगन्नाथं वागीशं वरदायकं सगुणं च गुणातीतं गोविन्दं गरुडध्वजं जनार्दनं जनानन्दं जानकी वल्लभं हरिं प्रणमामि सदा भक्त्या. नारायणं अचम्बरं दुर्गमेव च मे घोरे शत्रूणां परिपीडते विस्तराय सर्वेषु तथा निष्ठवयेषु च नामानि एतानि संकीर्त्य फलं ईप्सन्नवाप्नुयात्. सत्यनारायणं देवं वन्देऽहं कामदं प्रभुं लीलया विततं विश्वं येन तस्मै नमो नमः. सत्यनारायण स्वामिने नमः. प्रार्थनापूर्वक नमस्कारान् समर्पयामि. And the one good one take. Take one more. Repeat. Idam phalam maya deva sthapitam puratah tava tena me safala avaptihi bhavet mama janma janmani श्री रमादेवी समेता श्री सत्यनारायण स्वामिने नमः. प्रार्थना पूर्वक फलम समर्पयामि. Just pray what you have the wishes inside. You have to pray and keep it on food here. Once done the puja, that food you should have to eat. లేదంటే ఇది మరి రెండు ఉంటే రెండే వాళ్ళు చేస్తారు కదా. ఐదు ఏడుది ఇది హారతి మంగళహారతి. మా మంజు గారు లేదమ్మా చెప్పమని చెప్పండి. అదే చెప్పండి you can use that bit because that is your food. And this is whole akshatas in your hands. ప్రసాదం ఉంది ప్రసాదం నైవేద్యం కళాయిలో సరే అక్షర అందరికీ అక్షతలు The puja is done. We are going to now chanting the story. वागर्धा विवसंपृक्तो वागर्ध प्रतिवत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ.
शान्ताकारं भुजगसेनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यो वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं వాళ్ళు చదువుతారా నేను సత్యనారాయణ కథ సత్యనారాయణ కథ చాప్టర్ 1. Once upon a time, the great Shanak Muni and 88,000 other rishis assembled in the forest called Naimisaranya. Maharshyuta, who was well versed in narrating the Puranas, was also present at that time. Shanak Muni asked Maharshyuta, "O Maharshi, please tell us about a way by which man can attain salvation." Maharshyuta answered, "Even the great sage Narada asked Lord Vishnu the very same question. Listen very carefully, as I am going to tell you what Lord Vishnu himself told Narada Muni. During his travels to the various worlds, sage Narada came to visit to earth. There he saw the people suffering their lives due to their past karmas, results of actions from their current and past lives. Narada Muni was moved by witnessing such sufferings and thought of Lord Narayana, who is ever so kind and full of love for his devotees. So says Narada traveled to Vaikuntha and the abode of Lord Narayana. There he saw the beautiful sight of Lord Vishnu, adorned with his haunch, discus, mace and lotus in his four hands and with a garland around his neck. Narada spoke humbly, "O Supreme Lord, the savior of the distressed and the troubled, I surrendered the feet." Lord Vishnu asked, "Dear Narada, why have you come here? Tell me, what is troubling you and what you want, and I will fulfill your wishes." Narada replied, "O Bhagavan, people on the earth are suffering in many ways as a result of their own past sinful deeds. Please bestow the grace and tell me how they can be helped and how to end their sufferings." Lord Narayana spoke to Narada as follows. "Narada, because of your kindness and your wish to help mankind, you have asked me these questions, and because of my kindship with you, I will give you the answers. Mankind can be rid of all its sufferings by observing the Satyanarayana Vrata. This Vrata, when performed according to religious rites, will bring happiness, peace of mind and prosperity in this life and salvation beyond." On hearing these words, Narada was filled with joy and said, "O Lord, in your infinity grace, please tell me the details involved in the observing this Vrata and the fruits of and positive effects of such observance." Lord Narayana replied, "One full moon day, one must gather one's friends and relatives, perform the puja in the evening with the devotion and offer fruits, ghee, milk, curd, butter, wheat, flour, sugar and honey to the Lord. After the puja is finished, the story of Lord Satyanarayana must be read to one and all present for the puja. After reading the story, prasada must be distributed to all. The assembled Brahmins must be also fed and gifts must be given to them. If the puja is thus performed, it will bring fulfillment of one's wishes, particularly in this Kali Yuga. This will bring contentment of the devotees observing this Vrata." Thus the first chapter of Satyanarayana Katha, the Rivakanda of Skanda Purana. Jai Bolo Satyanarayana Bhagavan ki Jai. Offer the aksharas here. Proksha Vrihishcha Pundarika Akshtarika Namaha Om. Sprinkle the water. Avahita Ramadevi Sameda Satyanarayana Swamine Namaha. Sajjaskala Sakala Bhagan Nivedayami. Pranaya Swaha, Upanaya Swaha, Vyanaya Swaha, Udanaya Swaha, Samanaya Swaha, Brahmanaya Swaha. Tambula Sarvabhajaran Parakalpayami. Yat Vishnu Paramam Padakam Sadavasandhu Suraya Deve Vaksharatasam Tapte Prado Vibhanya Boja Dhruvatum Tasthivandate Vishnu Arya Paramam Patam Narayanaya Vidmahe Vasudevaya Dhimahi Tanno Vishnu Prachodayat Ananda Mangala Shubhakara Sundara Niraya
రక్షాం ధారయామి నమస్కరోమి ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద సత్యనారాయణ భగవాన్ की जय chapter 2 అక్షతలు ప్లేట్ నానా దిక్కేసి Maharshuta continues his narration. O land rishis, let me tell you stories about devotees who performed this puja in the past and achieved greatness. Once there lived a poor Brahmin in the city of Kasi. Blessed by his hunger, he used to wander around every day. Lord Vishnu, his all kindness, appeared before the poor Brahmin in the form of an old man and asked, "Why are you wandering around aimlessly?" The poor Brahmin replied, "Sir, I am a very poor Brahmin, unable to bear the pangs of hunger. I wander around begging for alms. If you know a way to help me out of my misery, pray tell me please." Whereupon Lord Vishnu, who was in the guise of an old man, said, "O Brahmin, Lord Satyanarayana bestows his graces and his devotees and removes their sorrows. So you should be observed this vrata and reap its benefits." Lord Vishnu then explained the details of the puja to the poor Brahmin and disappeared. The poor Brahmin immediately resolved to perform the Satyanarayana puja after a sleepless night. He got up early in the morning and went to beg for alms. His mind fixed only on the puja. That day he got a lot of money which he brought the necessary materials prescribed to him earlier by Lord himself, and performed the puja with his friends and relatives with grace of Lord Satyanarayana. He was able to come out of his poverty and lead a contented life. He continued performing this puja every month and finally attained salvation. The assembled rishis who were listening to the Maharshi then asked, "O great one, please tell us in detail who else performed the puja." Maharshuta then continued his narration. One day, when the poor Brahmin from Kasi was performing the puja, a woodcutter entered his house and asked for water. Seeing the puja being performed, the woodcutter inquired about the puja and its purpose. The poor Brahmin from Kasi was now prosperous due to the Lord Satyanarayana grace spoke as follows. This is called Satyanarayana puja. Anyone who performs this puja will get riches. I myself have been bestowed with wealth. The woodcutter was delighted to hear about this puja. He learned the proper way to perform the puja, ate the prasad and went on his way. With Satyanarayana, Lord Satyanarayana in his thoughts, he resolved in his mind that will perform the puja with whatever money he made that day. He went to the area in the city where rich people lived and sold wood for a good profit. With that money, he brought ghee, sugar, honey, butter, curd, milk, flour and fruits and performed the puja properly and with devotion along with his friends and relatives. By Lord Satyanarayana graces, he too acquired enormous wealth and lived comfortably and attained salvation. Thus the end, the second chapter of Satyanarayana Katha in the Rebekanda of Skanda Purana. Jai Bolo Satyanarayana Bhagavan ki Jai. Om Broksha Vrihitya Vandarigaksha into the water. Tatsadravarenyam Bhargo Devastri Mahe Dhiyo Yona Prachodayad Satyam Dharten Vrihijami Vartamastamrudavati Sangha Vardhamet Ramadevi Dasna Swam Satyaskara Sakalabhagan Vedayami Pranaispa Apanaispa Vyanaispa Udanaispa Samanaispa Rumanaispa Madhya Madhyavani Astav Rikshalam Bada Riksham Dhambula Sarvajaran Pujan Varkalpayami Om Srihakantaja Kalyanadethinam Srivenkatavasaya Srinivasaya Mangalam Mangalam Kausalendraya Maniya Gunatmane Arkavatnojaya Sarvabhaumaya Mangalam Anamadevi Sameta Satyanarayana Swamine Namaha Ananda Mangala Shubhakara Sundara Leelajanandara Dhyami Raksham Dharayami Namaskarami Satyanarayana Bhagavan ki Jai. ఏడుకొండలవాడ వెంకటరమణ గోవింద రఘురామ్ గారు మీరు గట్టిగా చెప్తానే ఎవరు చెప్పత్తా అంటే మీ ప్రజలు తెలియాలి అందరికి అందుకని బాగా రావాలి ఇంకా కాదు అంటే ఆ ముందు నేను రోజు కాముగా ఉంటున్నాను అని అనిపించుకోవడానికి
మేము చెప్పేస్తాం అన్ని. Chapter 3. Maharshita continued. For best of specifics, I will tell you another story. Long time ago, there lived a wise king named Ulkamukha. He had mastered all the senses and always spoke the truth. He went to the temple every day and gave gifts to the learned Brahmins. His lotus-faced wife as a pure and poised woman. One day the royal couple was performing Satyanarayana Puja on the banks of river Bhadrashila. At that time, a merchant called Sadhu sailed on a boat full of merchandise. Seeing the king performing the puja, Sadhu stopped the boat, got off and addressed the king humbly. O king, would you kindly tell me what you are doing with such devotion and great concentration? The king replied, O Sadhu, I have no children. In order that I may be blessed with children, I am worshipping Almighty Lord Satyanarayana. On hearing this, Sadhu said to the king softly and with respect, O king, kindly let me know how to perform the puja. I would also like to observe the vrata as I do have no children. The king proceeded to give the Sadhu, the merchant, all the details about performing the puja. Sadhu returned home happily and told on his wife about the encounter with the king and informed her that he has resolved to perform Satyanarayana Puja after a child is born. By divine grace, Sadhu's wife Leelavati conceived and child and in a due course of beautiful daughter was born to Sadhu and his wife. They named their daughter Kalavati. Sadhu did not perform the puja after the daughter's birth, and Leelavati dutifully reminded him about his promise to perform the puja. Sadhu said he will perform the puja once his daughter Kalavati got married. Sadhu then put the whole matter out of his mind and carried on with his work and daily life. In the meantime, Kalavati grew up and blossomed into a lovely girl. Sadhu sent a word to find suitable groom for his daughter. One of his messengers found a young and handsome boy from Vaishya family from Kanchananagar. Sadhu found the boy to be a suitable match for his beautiful daughter Kalavati. He celebrated his daughter's wedding with great pomp and show. But unfortunately, Sadhu completely forgot about his promises to perform the Satyanarayana Puja, for which he was soon to learn a big lesson about the importance of keeping serious promises, especially ones that are related to the kind and all-knowing Lord Satyanarayana. One day, Sadhu set up on a business trip with his son-in-law. He stopped to trade in the city of Ratnapura, which was ruled by King Chandraketu. Then events started to unfold as per the will of Lord Satyanarayana. Some thieves robbed King Chandraketu's treasury and were running away. The king's soldiers gave them hot pursuit. The frightened thieves threw all the things they had stolen from the place near Sadhu and son-in-law. The king's soldiers found the stolen goods near Sadhu and son-in-law and arrested and brought them before the king. Lord Satyanarayana Maya illusion was in full force by now. Without proper questioning, the king ordered that Sadhu and his son-in-law be chained and thrown into prison again because of Maya of Lord Satyanarayana. No one paid attention to Sadhu what he is saying in his own defense. King Chandraketu's soldiers had also confiscated all the merchandise of Sadhu and his son-in-law. Meanwhile, some robbers broke into the Sadhu's house and stole all the valuables. Sadhu's family therefore lost all their possessions. One day, due to extreme hunger, Kalavati left the house and wandered around looking for food. She arrived at a house where Satyanarayana Puja was being performed. With the puja was finished, she gladly accepted and ate the prasad that was handed to her. Leelavati asked her daughter where she had been, and Kalavati narrated her experience about the Satyanarayana Puja in some Brahmin's house. Leelavati remembered her husband's promise about performing the puja. She resolved to observe the vrata herself. She assembled her relatives and friends, performed the puja and prayed that he forgive all the sins committed by her family. The magnanimous Lord was pleased with Leelavati's prayers. He appeared King Chandraketu's dream and ordered him to release Sadhu and son-in-law as they were innocent. Lord Satyanarayana also warned the king
that he must follow the orders, or else he will face terrible consequence and risk losing his kingdom and his family. Next day morning, King Chandrakesu informed his counselors about his dream and ordered that he too merchandise be freed. Sadhu and his son-in-law stood before the king in fright, but the king asked for their forgiveness for his mistake and give them large gifts, and also returned their merchandise his soldiers had confiscated from them. Then king bade farewell to Sadhu and his son-in-law. Thus the end the third chapter of Lord Satyanarayana Katha in the Revakanda of Skanda Purana. Jai Bolo Satyanarayana Bhagavan ki. तत्सवितरपरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यं दत्तेन वरिष्ठयामि अमृतमस्तमृतमस्तमसे साङ्गाणसमेत रमादेवी समेत सत्नास्वामिने नमः आवाहि देवताभ्यो नमस्काल नारिकेल सकल भागान् निवेदयामि ओम प्राणाय स्वाहा अपानाय स्वाहा ओंज्ञानाय स्वाहा उदानाय स्वाहा सुमानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये वाणिमस्तो वृक्षालम्बादो वृक्षालम्बे शुद्धा आजमनीयं समर्पयामि ताम्बूला सर्वोपचारान् प्रकल्पयामि ओम कमला कुचसूच कुंकुमतो नियतारुणितारुलनीलतनो कमलाय तलोचनलोकपते विजयी भव वेङ्कटशैलपते विना वेङ्कटेशं नाथो नाथं सदा वेङ्कटेशं स्वरामि स्वरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ तमादेवी हरिस्नात्मामने नमः आनंद मंगल शुभकर सुंदर नीलाद्रस्यामि रक्षान् धारयामि नमस्करोमि सत्यनारायण भगवान की जय एडुकोंडवाड वेंकटरमण गोविंद चैप्टर 4 Sadhu and his son-in-law loaded their boat with the riches given to them by the king and sailed homeward. Sadhu's earnestness with respect to devotion the Lord in the past was questionable, and he was therefore still subject to testing by the Lord if he so desired. Lord Satyanarayana appeared before Sadhu in the form of an ascetic and asked him what he was carrying in his boat. Without realizing that the ascetic was indeed Lord Satyanarayana himself, Sadhu mockingly said, "You ascetic, where you are thinking upon stealing my things from the boat? We do not have any valuables in the boat. Anyway, all we have are some leaves and creepers." The ascetic told Sadhu, "So be it," and departed in great haste and stood by the shore. When Sadhu went back to the boat, he discovered to his horror that boat was filled with leaves and creepers. As he had falsely troubled ascetic, Sadhu fainted upon seeing this sight, but he was revived by his son-in-law, who thoughtfully said, "This must be the curse of the ascetic. He must be a mystic. Let's go and ask for the mistake, for the forgiveness." The two merchants went to the seashore where the ascetic was meditating. They fell at his feet and repeatedly begged for his forgiveness. Pleased by Sadhu's actions, the kind and magnanimous Lord Satyanarayana said, "Sadhu, do not weep. You suffer because of your promises again and again." On hearing this, Sadhu again prayed to Lord Satyanarayana, saying, "O Lord, even Brahma and other devatas cannot compare your form completely. How can I, with my limited knowledge, compare your various forms? I pray you, according to my limited knowledge, please show me your true form and bless me." Upon hearing this prayer, the Lord was pleased and granted his wishes and restored Sadhu's merchandise on the boat and disappeared. The two merchants then joyfully sailed homeward. On reaching their hometown, they sent a messenger to their respective wives so as to inform them about their safe arrival. At that time, Lilavati and Kalavati were in the middle of the performing Satyanarayana Puja. Lilavati finished the puja properly and asked Kalavati to do as well. Lilavati then hurried to the shore to meet her husband. In the her eagerness, Kalavati rushed through puja
and ran to meet her husband without taking her prasad. This action was the Kalavati was clearly an indicator of the lack of sincerity in her puja, which to her was a lower priority when compared to meeting her husband. Kalavati learned her lesson quickly, without any reason, due to the Lord's Maya. Kalavati saw the boat had capsized and her husband has drowned. Kalavati started weeping with great sorrow at the turn of events. Sadhu was at the loss to know what to do, but still wanted to help his daughter Kalavati. He announced that he will be performing the Satyanarayana Puja and prayed to Lord Satyanarayana again and again. At this juncture, Lord Satyanarayana, who is the savior of sinners, was very pleased and his voice was here to say, "O Sadhu, your daughter did not eat the prasad and thus did not finish the puja properly in her haste to see her husband. Let her go home, take the prasad and return with full faith in the Lord Satyanarayana." Kalavati, who was remorseful by this time, rushed home, took her prasad and ate it with great devotion. When she returned to the seashore, she was found her husband in his boat. Then Sadhu returned home happily with his wife, daughter and son-in-law. Since then Sadhu never failed to perform the Satyanarayana Puja every full moon day. With the Lord's grace, he enjoyed all the comforts in his world and finally attained salvation. Thus the end the fourth chapter of Satyanarayana Katha in the Revakanda of Skanda Purana. Jai Bolo Satyanarayana Bhagavan ki सत्यं दत्तेन वरहिञ्जामि अमृतमस्तमृतवस्कुणसे आवाहि रमादेवी समेत सत्यनारायण स्वामिने नमः सद्यस्काल सकल भागान् निवेदयामि पुराणाय स्वाहा अपादाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये वाणे मस्तो वृक्षाणं भानो वृक्षाणं के सिद्धान्वने समर्पयामि ताम्बूलादि सर्वोपचारान् पूजान् प्रकल्पयामि आनन्दमङ्गल दिव्य नीराजनम् नमस्ते अस्तु महामाये श्रीवीरे गुरुदिते शिंगलकटाहस्ते महालक्ष्मी नमोस्तुते श्रीं ह्रीं ह्रीं कमले कमलालये श्रीरत्नशीला श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः रमादेवी समेत सत्यनारायण स्वामिने नमः आनंद मंगल शुभकर सुंदर नीराजनं दर्शयामि रक्षान् धारयामि सत्यनारायण भगवान की जय। पंचमोऽध्यायः Chapter 5. Maharshuddha continued. Once there was a king called Tungadvaja who underwent a lot of misery after refusing the prasad from the Satyanarayana Puja. One day after hunting, he was sitting under a shady tree. Some cohorts were performing Satyanarayana Puja nearby. The king in his vanity refused the prasad they offered. When he reached the place, he found that his kingdom, his 100 sons, his wealth, everything was destroyed. Then it occurred to him that Lord Satyanarayana was probably displeased with him. He went back to the cowherds, prostrated himself before the Lord Satyanarayana altar and performed the Satyanarayana Puja with great devotion. Lord Satyanarayana showed his blessings and the king regained everything he had lost earlier. He lived happily and reached Vaikunta after his death. Maharshuddha said, "O holy men, I have narrated to you the Satyanarayana Katha, which was originally told by Lord Vishnu to sage Narada. By observing this pratha, mankind can attain salvation. In this Kali Yuga, observance of the vrata can be lead to gratification of one's wishes." Maharshuddha concluded his narration by telling the assembled rishis what blessings were given by the Lord to the people in the above stories. The poor Brahmin of Kasi was reborn as Sudama, the friend of Lord Krishna, who was blessed by Lord Krishna with prosperity and salvation. The woodcutter was reborn as Guha, who devotedly served Lord Rama and attained salvation. King Ulkamukha was reborn as Dasaratha, the father of Lord Rama himself. Sadhu was reborn as King Mayuradhwaja,
who won the test, Lord Krishna administered to him by offering his body to be cut into halves and offered for charity. The king Tungabhaja was reborn as Manu, the writer of laws, who gave to mankind the code of conduct for rightness. Thus they ended the 5th chapter of the narration of Maharshuta, after which Shaunak and other rishis returned to their respective places. Thus the chapter 5th end. Jai Bolo Satyanarayan Bhagavan ki Jai. Ma Vengadeswara Deeparavana mandi. அது தனியாக வைக்கலாம். அந்த பிளேட் இருக்காங்க, அதில் நாங்கள் கப்பு கொடுங்க, பக்கத்தில் இருக்கு, அதை கொடுங்க. இல்லைதா அந்த கப்பு தான் குங்குமம் போட்டு ஒரு நிமிஷம். ஹோமம் இல்லை, అన్ని హోమాలు అయిపోయింది. சொல்லலாம் ఒక నిమిషం. దీపారాధన పన్నెండు చూడండి, அப்புறம் தூபதீப நைவேத்தியம், மந்திரபுஷ்பம். அப்படியா? அப்படிதான் మీరు అప్పుడుదానే రఘురామ గారు కదా, ఆయన ఏం చెప్తే అదే మంత్రం ఇక్కడ. So you can share it. ఒక్క నిమిషం నాన్న, దీపవేత్తంగా చెప్తాను చదువు కానీ. పరమేశ్వర ప్రీత్యర్థం యజమానస్య కులదేవతా భూనీలాన్వేద ప్రసన్న వెంకటేశ్వర స్వామి వేదానుగ్రహ ప్రసాదిత్యర్థం నూతన దంపత్యో అన్యోన్య ద్వారా సుఖజీవన సిద్ధ్యర్థం జ్యోతిస్వరూప అదివేద వెంకటేశ్వర దీపారాధనం కరిష్యే. ఓన్లీ బోత్ ఆఫ్ యు. ఏడుకొండవాడ వెంకటరమణ గోవింద, దిగాలవాడ ఆపద్బాంధవ గోవింద, తిరుమలవాస గోవింద. Yes, you can start. వెంకటశైలముదారమతే జనకాభిమతాదికదానరతాన్ హరదేవదయాదగితాన్నిగమై కమలాదయతాన పరంకలయే. కరవేణురమావసకోపవధు శతకోటివృతాత్మరకోటి సమా రవిపల్లవిమతా సుగదా వసుదేవసుతాన పరంకలయే. అభిరామ గుణాగరదాశరథే జగదేవ ధనుర్ధర ధీరమతే. రఘునాయక రామ రమేశ విభో వరదో వనదేవ దయా జలదే. అవనీతనయా కమనీయకరం రజనీకర చారుముఖాంబురుహం. రజనీచరరాజతమో విహిరం మహనీయమహం రఘురామమయే. సుముఖం సుహృదం సులభం సుఖదం స్వరుజం చ సుఖాయ మమోఘశరం. అపహాయ రఘుత్వయమన్యమహం నకంచన కంచన జాతు భజే. వినా వెంకటేశం ననాదో ననాద సదా
वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ अहं दूरदर्शे पदाम्बोजयुग्मं प्रणाये च यागस्य सेवां करोमि सहुसेवया नित्यसेवा फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश अज्ञानिना मया दोषान् शेषान् विहितान् हरे क्षमः सत्त्वं शेषशैलशिखामणे ईशानां जगतोऽस्य वेङ्कटपते विष्णोः परां श्रेयसी तद्वक्षस्थलनित्यवासरसिकां गच्छान्ति सम्पद्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। ॐ नमो भगवते वेङ्कटेशाय भवभयहरणाय गजवरवरदाय हरहराय श्रीमते तत्त्वरूपाय सकलचराचरनिधानाय अकलहिल्लेन्द्रमालोलाय कुमारश्रेष्ठस्वैधिनी द्वादशभुजाय शिवकोचराय नरलोकेश्वरमायिने महिमोदाय वेदसाराय ॐ श्रीं क्लीं सौं नमो वेङ्कटेशाय नमः। केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः ओं गोविन्दाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं शङ्करणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं निरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अथोक्षयाय नमः ओं नरसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनानुपेन्द्राय नमः श्रीकृष्णाय नमः ओं श्रीकृष्णपरब्रह्मणे नमो नमः ओं नानाविधपरिमलपत्रपुष्पाणि समर्पयामि ध्रुवमाग्रापयामि दीपं दर्शयामि। தேங்காய் இருக்காங்க எல்லாம் இருக்கு அந்த பழம் கொடுங்க ఒకటే ఉంది 2-3 పండు అదే పానకం అలా ఉంది అందులో ఏం చేసి அந்த பழத்துல Abhishek, take the mangoes and keep it on the plate. And take the palm leaf, sprinkle the water on top of prasadam and these fruits. आवाहि देवताभ्यो नमः रमादेवी समेत सत्यनारायण स्वामिने नमः भूनीलाल वीरुंगा समेत ज्योतिस्वरूप प्रसन्न वेंकटेश्वर स्वामिने नमः महाकाली महालक्ष्मी महास्वरूपा श्रीवृंदावना भट्टाम्बिकायै नमः सद्गुरु साईनाथाय नमः गृहदेवताभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः श्री राधा कृष्ण देवताभ्यो नमः आवाहि देवताभ्यो जस्कारशेषः गुरुना अमृतोभारं श्रुतबलं मुद्गतरूपं गुणविष्टन्वेदयामि ओम प्राणाय स्वाहा ओम भवानाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदाराय स्वाहा ओम ब्रह्मणे स्वाहा ओम मध्ये मध्ये वाणि समर्पयामि अस्तो वृक्षालं भातो वृक्षालं के सिद्धा आन्वयं समर्पयामि ताम्बूला धर्मपुजानां परिकल्पयामि ताम्बूलान्ते आन्वयं समर्पयामि one drop of water आनंदमंगला दिव्य नीराजनम ओम हिरण्यपात्रं मधो पूर्णं ददाति उदयो दानीति एकदा ब्रह्मणोपादे एकदे यजमानः सत्येजो ददाति मक्खी का सब पक्का बैठने नल्ला वेदा आशीर्वाद दीजिए కొంచెం ओम हिरण्यपात्रं मधो पूर्णं ददाति उदयो दानीति धर्मण उपहरते गणेशमान आयुस्तेजो ददाति हिरण्यपात्रं मधो पूर्णं ददाति उदयो
ब्रह्मणोदानीदेकदां ब्रह्मणोपहरदेकदेवयजमान आदिस्तेजो ददाति आनन्दमङ्गल शुभकर सुन्दर वीरादर्शयामि रक्षां धारयामि नमस्करोमि सत्यनारायण भगवान की ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् प्रजवान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् प्रजवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् वेद आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योत्तरावं प्रतिष्ठितां वेद प्रत्येपदिष्टते किन्तद्विष्णोर्बलमाहुः कादेप्तिक्यं भरायणो एको यद्धारयद्देवः रेजते रोदसे वभे वादात् विष्णोर्बलमाहुः अक्षरादीप्तिरुच्यते त्रिवदाब्धारयद्देवः यद्विष्णोरेकमुत्तमम् आसनुष्पप्रधनुष्प उद्धमादवसन्धमा आदित्ये चन्द्रवन्नानाम् गर्भमादेह्यपमान इदः शक्तकं सूर्यगदम् चन्द्रमसेन संकृते मारादं जनया ग्रेग्निम् एको रुद्रमुच्यते राजाधिराजाय प्रदय्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय भक्ष्यो कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायु ॐ तदात्मा ॐ तत्सत्यो ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्धस्तरदिभूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्तं वहत्कारस्तमिन्द्रः पुरुं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः सन्तदा भापोज्यो धीरसोऽमृतं ब्रह्म भूर्भुवस्सुवरो नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् निरञ्जनाय विद्महे निराभासाय धीमहि तन्नः श्रीनिवासः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् सच्चिदानन्दाय विद्महे ज्ञानस्वरूपाय धीमहि तन्नः साईनाथः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां
ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु शिवो यो वेदानोत्तर प्रोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रकटने यस्य यः परस्य महेश्वरः सांगसुरवार्मेद उमादेवी समेत सत्यनारायण स्वामिने नमः भूनीला विवेलुंगालप्रसन्न वेंकटेश्वर स्वामिने नमः तमपादारंदयो वेदोक्त भक्तिपूर्वक सुवर्ण दिव्य मंत्रपुष्पाक्षतां समर्पयामि यानि कानि च पापानि दण्डनानि च नानि विनश्यन्ते प्रदक्षिणते वदे मृगक्षवानासाय मृगक्षवसिद्धये प्रदक्षिणं करोमि त्वा प्रसीद जनार्दन अन्यथा रन्नास्ति तवे रतमम तस्मात् कारणभावेन रक्ष रक्ष जनार्दन रक्ष जगदीश्वर आवाहि देवताभ्यो नमः ओम् आत्मप्रदक्षिण नमस्कारान् समर्पयामि पुरसा सरसा दृष्ट्या मनसा वचसा तदा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामः अष्टांगमुच्यते साष्टांग नमस्कारः you have to bend whole body You have to complete 8 stand away. You will be on your knees like this. She'll show you this. Just like this. Okay, like that. Can you all right? That's good. కొంచెం వెనక్కి కొంచెం వెనక్కి వెళ్ళాలి చేతులు ముందుకు వెళ్ళాలి ముందుకు చెప్పండి ఇది ఇక్కడ साष्टांग नमस्कारान् समर्पयामि okay done మీరు ఒక్క నిమిషం నుంచొని అందరూ అక్షతలు వేసేయండి వచ్చేసి You guys stand here. Everybody come and offer the Rakshata. Almost done. Just give it 10 minutes. సర్వర్ పద్ధతి మళ్ళీ కావాలా కావాలి కదా అది ఒక్కరు అందరూ వేస్తున్నారు కదా అందరూ అక్షతలు వేస్తున్నారు బరువు పట్టలేదు అవునా Snooping in our WhatsApp group. Yes. Hey, good job. You know, I loved it actually. Initially it doesn't want. Oh, yeah. Okay, we should. So you guys do have some. Yeah, that's good. I took some pictures and I see these guys and I'm trying to rub the back of my lenses off thinking I got some pictures I took of you. Because I'm like, I looked at my back of my phone several times between all of them. Excellent job. That sounded very close to the Come on, yes.
Good job. Nice song. Second time I heard it. Oh yeah. Oh yeah. I think they did. We're actually विकार मिटाओ पावरो दे
मान धन सब है तेरा स्वामी बाबा तुझे तेरा तेरा तुझको अर्पण तेरा तुझको अर्पण चाला के मेरा ओम जय जगदीश हरे जय जगदीश हरे स्वामी जय जगदीश हरे भक्तजनों के संकट साधजनों के संकट क्षण में दूर करे ओम जय जगदीश हरे नारायण नारायण ओम सत्यनारायण नारायण नारायण ओम नारायण नारायण ओम सत्यनारायण नारायण ओम सत्यनारायण नारायण ओम जय सद्गुरुदेवा नारायण नारायण ओम लक्ष्मी नारायण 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 ओम नारायण नारायण ओम लक्ष्मी नारायण नारायण ओम लक्ष्मी नारायण नारायण ओम जय सद्गुरुदेवा त्वमेव माता च पिता त्वमेव त्वमेव बन्धु सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव कर्तव्यं त्वमेव देव कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यज्ञः सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि सत्यनारायण भगवान की जय असतो मा सद्गमया तमसो मा ज्योतिर्गमया मृत्योर्मामृतगमया लोका समस्ता सुखिनो भवन्तु ओम शांति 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 You both of you sit down. కొంచెం पूजा क्रियादिषु न्यूनं संपूर्णायाति सत्यो वन्दे तवच्युतं तन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तते अनेन यजमानः संकल्पितपूर्वता आचरिता श्रीरमादेवी समेत सत्यनारायण स्वामी भक्तपूजनेता भगवान् सर्वात्मकः आवाहिता देवता सुप्रीतः सुप्रसन्ना वरदा भवतु एतत्फलं परमेश्वरार्पणमस्तु नमस्कारं अपराधा सहस्राणि क्रियन्ते अहर्निशं मया दासोऽयम् इति मां मत्वा क्षमस्व परमेश्वर जगदीश्वर mistakes at the time of all the puja may be more than 1000 mistakes. Please accept my mistakes and please bless me truly. మంజు గారు జానకి గారు జానకి గారు ఎక్కడ రావాలి ఇక్కడికి కబుర్లు గారు వస్తే అన్ని మీ హ్యాండ్ ఉన్నారు రవి గారు ఎదుర్కొంటారు మా వదిలే మా అదే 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 మీ హ్యాండ్
అయితే పసుపుతో కొంచెం సుధా పర్వాలేదు పెట్టించేస్తున్నాను. ఉన్నాయి పళ్ళు పెట్టించాను. ఉన్నాయి ఉన్నాయి. ఓం సుమంగళేర్యం మధురిమాగసమేత పశ్యతా సౌభాగ్యవస్తే దత్తాయాధాస్తం విపరీతనా ఇవం వస్త్రాణి వేవసావసాదేవర్చిత్రవంతమో సర్గా అవాతిరవంత్రావృణాదజేతే. మీ నాన్నగారు చిరాగ్ భట్ గారు మీ యొక్క నూతన వివాహ రమాదేవి సమేత సత్యనారాయణ వర్ధ మహోత్సవంతో పుత్రగణ ఆశ్రయించింది. పట్టు చీరలు పశువులు ధర్మాడు అల్లుండి ఆశ్రయించింది. పట్టు మొదలు కద్భయం కంపర్వర్డ్. Otherwise, you come that side because they are taking photograph. Okay. I can hold it. Both of you hold this. Bhaiya. Yes. Hold both of you. See there. ఓకే నాన్న. శతమానం భవతి శతాయుః పురుషేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్టతి. ఓకే టేక్ ద ఇంకా పట్టు. Let me take this Diya, Kanak and Sahana. Just do pranams to your dad and mom. Okay. Just from there. Just, yeah. And put the, Right away they want promotion, but once residency is going to Columbus at that time they want promotion definitely. After 1 year, శీఘ్రమే సుపుత్ర ప్రాప్తిరస్తు. అవన్నీ అంటే రెసిడెన్సీలో 2 అని చెప్పారు. నేను చెప్పా 1 year చెప్పా. మీరు 1 year చెప్పారు కానీ మన వారు ఉంటారు కదా, అది 2 ఏళ్ళు. After శీఘ్రమే సుపుత్ర ప్రాప్తిరస్తు means after 1 year have kids. Okay. After the next event. What is that? ప్రసాదం ఇచ్చారా? అయిపోయింది. అయితే ఆ బిడ్డని ఇస్తే ఎవరన్నా పంచుతారు. ఎవరన్నా ఇచ్చేవాళ్ళు వస్తారు. ఎక్కువే వస్తారు. అంటే ఆశీర్వచనాలు ఇస్తారా? ఆశీర్వచనాలు యో వైదాం బ్రహ్మణో వేద అమృతేన వృతాంబరే తస్మై బ్రహ్మజ బ్రహ్మాజ ఆయుర్కీర్తిం ప్రయాన్గదో భాగదేవైనం ప్రళయతే బ్రాహ్మణా ఋషేయ ఉద్ధరేద్ బ్రాహ్మణో వే సర్వదేవతా సర్వాభిరేవైనం దేవతా విద్ధరతి యావదీర్వే దేవతాస్తాత్ సర్వావేది విధి బ్రాహ్మణే వసంతి తస్మాత్ బ్రాహ్మణేభ్యో వేదభ్యో దివే దివే నమస్కృత్యాన్నాస్మినం కీర్తయేత ఏవ దేవతా ప్రీణాది హరియాభ్యానందరాయ ధర్మోద్ధరివర్గాప్తే సర్వస్కరిచ్చే సర్వదేవతేనాభ్యో ధర్మేతి ఓం ఆదిత్యాగ్నే అభిజోనిషానో ప్రయోదేవి ఆకళ్యాని తద్వాసోభమానే పుత్రాం సతతం దీర్ఘమాయు. ఓం కళ్యాణి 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 తన్వా కళ్యాణి కళ్యాణి తన్వా తన్వా కళ్యాణి
तन्वा शोभमाने शोभमाने तन्वा कल्याणी कल्याणी तन्वा शोभमाने तन्वा शोभमाने शोभमाने तन्वा तन्वा शोभमाने रयं पुत्रान् सततं दीर्घमायुः सततं पुत्रान् पुत्रान् सततं सततं पुत्रान् पुत्रान् सततं सततं दीर्घं दीर्घं सततं सततं दीर्घमायुरायुर्दीर्घं दीर्घं सततं सततं दीर्घमायुः दीर्घमायुरायुर्दीर्घमायुः आयुरित्यायुः शतमानं भवति शतायुः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये అందరూ ముందుకు వచ్చేయండి సార్ బ్యాక్ నుంచి కాకుండా ఆయుష్యేవేంద్రియే ప్రతిష్టతి అవడానికి అట్లా అంతే కరెక్ట్ ఓకే ఇట్స్ గుడ్ All the four corners. And make it like a ప్లీజ్ కమ్ ఫ్రెండ్స్ అండ్ ధనం శంభవత్రలాభకం సదసం వత్సరం దీర్ఘమాయు రోచనా రోచమాన శోభన శోభమాన కళ్యాణ ఆయన వేస్తారు అందులో వేయండి ఒక్క నిమిషం ఆగండి ఇంకెవరన్నా ఉన్నారేమో చూద్దాం అగ్రహం గారు అక్కడ ఎవరన్నా భగవాన్ ఉన్నారండి ఓం దంపత్యో అన్యోన్య సిద్ధి ద్వారా సుఖజీవ సిద్ధ మహాంతరం యజమానస్యాదేవతా భూనీలా ప్రసన్న వెంకటేశ్వర ప్రసాదాదు యజమాన గృహే ధన కనక వస్తువాహన పుత్ర భౌత్రావృత్వార యజమాన సంకల్పిత ఉద్యోగ కార్యవహారే సమస్త ప్రతిబంధక నివృత్తి ద్వారా సకల విద్యాపారంగత సిద్ధి ద్వారా విశేష ఉద్యోగ ప్రాప్తి మహాంతోలు నందో తతంగా క్షిప్రమేవ అతిశీఘ్రమేవ సుగుణాదేవ జీవన్ సుముద్రావాప్తో వంశాభివృద్ధిరస్తు గోత్రాభివృద్ధిరస్తు ఆచంద్రార్కం వంశాభివృద్ధి పునః పునః అనేక శుభకార్య శుభలావాప్తిరస్తు మహాంతోలు సంతు యజమానస్య కామా సుమంగళేర్యం మధురమాగృహేర్భాగవతేర్పయాధాస్తంభపరీతనా మీ మేనమావ గారు నమస్కార పంతులు గారు మీ యొక్క రమాదేవి సమేత వర్మోహోత్సవందు ఆ మేనల్లోని కుమార్తెను ఆశించింది విశేష ప్యాకెట్ Congratulations both of you. Thank you. Happy married life. Thank you. అయిపోయింది నాన్న ఒక్కసారి ఆ కవర్లో పక్కన చేసాం ఒకసారి నమస్కారం చేసుకో ఒకసారి నమస్కారం చేసుకో స్టే హియర్ కమ్ ఓవర్ దేర్ కమ్ హియర్ both of you do నమస్కారం సభాయే నమః గట్టిగా Sorry, they are very happy for your presence for last 3 days and this is the final party I think. They want personal time from the evening, so don't disturb them. But take lunch. I think outside, outside lunch is ready. Please go everybody take lunch and bless them one more time. Thank you. శుభాశీర్వాదం ధన్యవాదం
ధన్యవాదాలు ధన్యవాదాలు అందరికి కూడా రవి గారి నుంచి స్పెషల్ థ్యాంక్స్. ఎందుకంటే లాస్ట్